भवन्तु। यासागं राजा वरुणो याति मध्ये सत्यान् ऋते अवपश्यन् जनानां मधुश्च्युतः शुचयो याः पावकास्तान् आपश्यग्रस्यो न भवन्तु। यासां देवा दिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति। याः पृथिवीं पयसोन्दन्ति शुक्रास्तान् आपश्यग्रस्यो न भवन्तु। शिवेन मा चक्षुषा पश्यत पश्शिवया तनुवोपस्पृशत त्वचं मे।